शमयति शमयत्येन मे वै वैनकं शमयति येनकं शमयति शमयत्येन मेनकं शमयति न शमयत्येन मेनकं शमयति न शमयति शमयति नास्यास्य न शमयति शमयति नास्यास्य न नास्य रुद्रो रुद्रोस्य न नास्य रुद्रः रुद्रोस्यास्य रुद्रो शान्तो शान्तो रुद्रोस्यास्य रुद्रो शान्तः रुद्रो शान्तो शान्तो रुद्रो रुद्रो शान्त उपोत्थायोपोत्थाय शान्तो रुद्रो रुद्रो शान्त उपोत्थाय शान्त उपोत्थायोपोत्थाय शान्तो शान्त उपोत्थाय प्रजां प्रजामुपोत्थाय शान्तो शान्त उपोत्थाय प्रजामुपोत्थाय प्रजां प्रजामुपोत्थायोपोत्थाय प्रजां पशून् पशून् प्रजामुपोत्थायोपोत्थाय प्रजां पशून् उत्थाय पशून् पशून् प्रजां प्रजां पशूनभ्यभिपशून् प्रजां प्रजां पशूनभीयामिति पशूनभ्यभिपशून् पशूनभिमन्यते मन्यतेभिपशून् पशूनभिमन्यते मन्यतेभ्यभिमन्यते दश दश मन्यतेभ्यभिमन्यते दश मन्यते दश दश मन्यते मन्यते दश हवीगुंषि हवीगुंषि दश मन्यते मन्यते दश हवीगुंषि हवीगुंषि दश दश हवीगुंषि भवन्ति भवन्ति हवीगुंषि दश दश हवीगुंषि भवन्ति हवीगुंषि भवन्ति भवन्ति हवीगुंषि हवीगुंषि भवन्ति नव नव भवन्ति हवीगुंषि हवीगुंषि भवन्ति नव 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 भवन्ति भवन्ति नव वै वै नव भवन्ति भवन्ति नव वै वै नव नव वै पुरुषे पुरुषे वै नव नव वै पुरुषे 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 वै वै पुरुषे प्राणाः प्राणाः पुरुषे वै वै पुरुषे प्राणाः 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 पुरुषे पुरुषे प्राणानाभिर्नाभिः प्राणाः पुरुषे पुरुषे प्राणानाभिः प्राणानाभिर्नाभिः प्राणाः प्राणानाभिर्दशमे दशमे नाभिः प्राणाः प्राणानाभिर्दशमे प्राणा इति प्राणानाभिर्दशमे दशमे नाभिर्नाभिर्दशमे प्राणान् प्राणान् दशमे नाभिर्नाभिर्दशमे प्राणान् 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 दशमे दशमे प्राणानेवैव प्राणान् दशमे दशमे प्राणानेव प्राणानेवैव प्राणान् प्राणानेव यजमाने यजमान एव प्राणान् प्राणानेव यजमाने प्राणानिति यजमाने यजमान एवैव यजमाने दधाति दधाति यजमान एवैव यजमाने दधाति यजमाने दधाति दधाति यजमाने यजमाने दधात्यथो अथो दधाति यजमाने यजमाने दधात्यथो अथो दधाति दधात्यथो दशाक्षरा दशाक्षराथो दधाति दधात्यथो दशाक्षरा दशाक्षरा दशाक्षराथो अथो दशाक्षरा विराट् विराट् दशाक्षराथो अथो दशाक्षरा विराट् दशाक्षरा विराट् विराट् दशाक्षरा दशाक्षरा विराडन्नमन्नं विराट् दशाक्षरा दशाक्षरा विराडन्नं दशाक्षरेति दशाक्षरा विराडन्नमन्नं विराट् विराडन्नं विराट् विराडन्नं विराट् विराडन्नं विराडिति विराडन्नं विराट् विराडन्नमन्नं विराट् विराजि विराजि विराडन्नमन्नं विराट् विराजि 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 विराट् विराट् विराज्येवैव विराजि विराट् विराट् विराज्येव विराज्येवैव विराजि विराज्येवान्नाद्येन्नाद्य एव विराजि विराज्येवान्नाद्ये राजीति विराजीवान्नाद्येन्नाद्य एवैव प्रत्यन्नाद्य एवैवान्नाद्ये प्रतिन्नाद्ये प्रतिप्रत्यन्नाद्येन्नाद्ये प्रतिष्ठति तिष्ठति प्रत्यन्नाद्येन्नाद्ये प्रतिष्ठति नित्यन्नाद्ये प्रतिष्ठति प्रतिष्ठति छन्दोभिश्छन्दोभिरेष वैवा एष छन्दोभिः
पृष्ठैश्चेतव्यः पृष्ठैस्तोमैः पृष्ठैश्चेतव्यः पृष्ठैश्चेतव्य इति चेतव्यः पृष्ठैश्चेतव्य इति चेतव्यश्चेतव्य इत्याहुराहुरिति चेतव्यश्चेतव्य इत्याहुर्यद्यदाहुराहुर्यदेतान्येतानि यदाहुराहुर्यदेतानि यद्यदेतानि हवीगुंषि हवीगुष्येतानि यद्यदेतानि हवीगुंषि एतानि हवीगुंषि हवीगुष्येतान्येतानि हवीगुंषि निर्भवति निर्भवति हवीगुष्येतान्येतानि हवीगुंषि निर्भवति निर्भवति हवीगुंषि हवीगुंषि निर्भवत्युतुभिर्निर्भवति हवीगुंषि हवीगुंषि निर्भवत्युतुभिर्निर्भवति निर्भवत्युतुभिरेवैवत्तुभिर्निर्भवति निर्भवत्युतुभिः पृष्ठैश्चनुते इत्याहुराहुरित्यभिजित्या अभिजित्या इत्याहुरिजित्या इत्यभिजित्या हुर्यद्यदाहुराहुर्यदेतान्येतानि यदाहुराहुर्यदेतानि यद्यदेतानि हवीगुंषि हवीगुष्येतानि यद्यदेतानि हवीगुंषि एतानि हवीगुंषि हवीगुष्येतान्येतानि हवीगुंषि निर्भवति निर्भवति हवीगुष्येतान्येतानि हवीगुंषि निर्भवति निर्भवति हवीगुंषि हवीगुंषि निर्भवति दिशां निर्भवति निर्भवति दिशाम् अभिजित्या अभिजित्ये दिशां निर्भवति दिशाम् अभिजित्ये दिशाम् अभिजित्या अभिजित्ये दिशाम् अभिजित्या एतयैतयाभिजित्ये दिशाम् अभिजित्या एतया एतयैतयाभिजित्या अभिजित्या एतया वै वा एतयाभिजित्या अभिजित्या एतया वै अभिजित्या एतया वै वा एतयैतया वा इन्द्रमिन्द्रं वा एतयैतया वा इन्द्रं इन्द्रमिन्द्रं वै वा इन्द्रं देवा देवा इन्द्रं वै वा इन्द्रं देवा देवा इन्द्रमिन्द्रं देवा अयाजयन् अयाजयन् देवा इन्द्रमिन्द्रं देवा अयाजयन् अयाजयन् देवा देवा अयाजयन् तस्मादयाजयन् देवा देवा अयाजयन् तस्मात्
याजयन्नयाजयन् तस्मादिन्द्रसभ इन्द्रसभस्तस्मादयाजयन्नयाजयन् तस्मादिन्द्रसभः तस्मादिन्द्रसभ तस्मादिन्द्रसभ एतयैतयेन्द्रसभस्तस्मात् तस्मादिन्द्रसभ एतया एतयैतयेन्द्रसभ इन्द्रसभ एतयामनुम् मनुमेतयेन्द्रसभ इन्द्रसभ एतयामनुम् इन्द्रसभ इति इति मनो सवः यथा जतेन्द्रो देवानामिन्द्रो यथा जतेन्द्रो देवानामिन्द्र इन्द्रो देवानां यथा यथा देवानामिन्द्र इन्द्रो देवानां यथा यथा देवानां यथा मनर्यथा देवानां यथा मनो यथा यथा मनुष्याणां मनुर्यथा यथा मनुष्याणामेवमेवं मनुष्याणामेवं भवति भवत्येवं मनुष्याणामेवं भवति भवत्येवमेवं भवति यो भवत्येवमेवं भवति यः यो भवति भवति य एवमेव यो भवति भवति य एवं यो य एवं विद्वानेवं यो य एवं विद्वानेकमेवं विद्वानेतयैतया विद्वानेतयेष्ट्यैतया विद्वानेतयेष्ट्यैतयैतयेष्ट्यायजते यजत इष्ट्यैतयैतयेष्ट्यायजते इष्ट्येष्ट्यायजते दिग्वतेर्दिग्वतेर्यजत इष्ट्येष्ट्यायजते दिग्वतेर्दिग्वतेर्यजते यजते दिग्वते पुरोर्वाक्या दिग्वतेर्यजते यजते दिग्वते पुरोर्वाक्या दिग्वते पुरोर्वाक्या भवन्ति पुरोर्वाक्या दिग्वते पुरोर्वाक्या भवन्ति दिग्वतेर्वाक्या भवन्ति पुरोर्वाक्या भवन्ति सर्वासां भवन्ति पुरोर्वाक्या भवन्ति सर्वासां इति पुरः अनुवाक्या सर्वासां भवन्ति सर्वासां दिशां सर्वासां भवन्ति सर्वासां दिशां सर्वासां दिशामभिलिप्त्यै दिशां सर्वासां दिशामभिलिप्त्यै दिशामभिलिप्त्यै प्राणतो निमिषतो निमिषतः प्राणतो निमिषतः
अस्यास्य द्विपदश्चतुष्पदश्चतुष्पदो द्विपदो अस्यास्य द्विपदश्चतुष्पदः द्विपदश्चतुष्पदश्चतुष्पदो द्विपदो द्विपदश्चतुष्पदः कस्मै कस्मै चतुष्पदो द्विपदो द्विपदश्चतुष्पदः कस्मै द्विपदः चतुष्पदः कस्मै कस्मै चतुष्पदश्चतुष्पदः कस्मै देवाय देवाय कस्मै चतुष्पदश्चतुष्पदः कस्मै देवाय कस्मै देवाय देवाय कस्मै कस्मै देवाय हविषा हविषा देवाय कस्मै कस्मै देवाय हविषा देवाय हविषा हविषा देवाय देवाय हविषा विधेम विधेम हविषा देवाय देवाय हविषा विधेम हविषा विधेम विधेम हविषा हविषा विधेम विधेमेति विधेम उपयामगृहीत उपयामगृहीतोऽसि प्रजापतये प्रजापतये उपयामगृहीत उपयामगृहीतोऽसि प्रजापतये उपयामगृहीत इत्युपयामा गृहीतः प्रजापतये प्रजापतये स्यसि प्रजापतये त्वा त्वा प्रजापतये स्यसि प्रजापतये त्वा प्रजापतये प्रजापतये त्वा दुष्टं दुष्टं त्वा प्रजापतये प्रजापतये त्वा दुष्टं प्रजापतय इति प्रजापतये दुष्टं त्वा दुष्टं गृह्णामि गृह्णामि दुष्टं त्वा दुष्टं गृह्णामि दुष्टं गृह्णामि गृह्णामि दुष्टं दुष्टं गृह्णामि तस्य तस्य गृह्णामि दुष्टं दुष्टं गृह्णामि तस्य तस्य गृह्णामि गृह्णामि तस्य ते तस्य गृह्णामि गृह्णामि तस्य ते तस्य ते द्यौर्द्यौस्ते तस्य ते द्यौर्द्यौस्ते द्यौर्महिमा महिमा द्यौस्ते द्यौर्महिमा महिमा महिमा द्यौर्द्यौर्महिमा नक्षत्राणि नक्षत्राणि महिमा द्यौर्द्यौर्महिमा नक्षत्राणि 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 महिमा महिमा नक्षत्राणि रूपकं रूपं नक्षत्राणि महिमा महिमा नक्षत्राणि रूपं नक्षत्राणि रूपकं रूपं नक्षत्राणि नक्षत्राणि रूपमादित्य आदित्यो रूपं नक्षत्राणि नक्षत्राणि रूपमादित्यः आदित्य आदित्यो रूपकं रूपमादित्यस्तेत आदित्यो रूपकं रूपमादित्यस्ते आदित्यस्तेत आदित्य आदित्यस्ते तेजस्तेजस्त आदित्य आदित्यस्ते तेजः तेजस्ते तेजस्तस्मै तस्मै तेजस्ते तेजस्तस्मै तेजस्तस्मै तस्मै तेजस्तेजस्तस्मै त्वा त्वा तस्मै तेजस्तेजस्तस्मै त्वा त्वा तस्मै तस्मै त्वा महिम्ने महिम्ने त्वा तस्मै तस्मै त्वा महिम्ने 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 त्वा महिम्ने प्रजापतये प्रजापतये महिम्ने त्वा महिम्ने प्रजापतये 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 महिम्ने महिम्ने प्रजापतये स्वाहा स्वाहा प्रजापतये महिम्ने महिम्ने प्रजापतये स्वाहा प्रजापतये स्वाहा स्वाहा प्रजापतये प्रजापतये स्वाहा स्वाहेति स्वाहा आत्मदा आत्मदा योय आत्मदा बलदा बलदा आत्मदा योय आत्मदा बलदा आत्मदा बलदा बलदा आत्मदा आत्मदा बलदा यस्य यस्य बलदा आत्मदा आत्मदा बलदा यस्य आत्मदा इत्यात्मा यस्य यस्य बलदा बलदा यस्य विश्वे विश्वे यस्य बलदा बलदा यस्य विश्वे इति बलदा विश्वे विश्वे यस्य यस्य विश्व उपासत उपासते विश्वे यस्य यस्य विश्व उपासते उपासत उपासते विश्वे विश्व उपासते प्रशिषं प्रशिषं उपासते विश्वे विश्व उपासते प्रशिषं उपासते प्रशिषं प्रशिषं उपासत उपासते प्रशिषं यस्य यस्य प्रशिषं उपासत उपासते प्रशिषं यस्य आसते प्रशिषं यस्य यस्य प्रशिषं प्रशिषं यस्य देवा देवा यस्य प्रशिषं प्रशिषं यस्य देवा प्रशिषं यस्य देवा देवा यस्य यस्य देवा देवा छाया छाया यस्य यस्य छायामृतमृतं छाया यस्य यस्य छायामृतं छायामृतमृतं छाया छायामृतं यस्य यस्यामृतं छाया छायामृतं यस्य यस्यामृतमृतं यस्य मृत्युर्मृत्युर्यस्यामृतमृतं यस्य मृत्युः यस्य मृत्युर्मृत्युर्यस्य यस्य मृत्युः कस्मै कस्मै मृत्युर्यस्य यस्य मृत्युः कस्मै कस्मै
कस्मै मृत्युर्मृत्युः कस्मै देवाय देवाय कस्मै मृत्युर्मृत्युः कस्मै देवाय कस्मै कस्मै देवाय हविषा हविषा देवाय कस्मै कस्मै देवाय हविषा हविषा देवाय देवाय हविषा विधेम विधेम हविषा देवाय देवाय हविषा विधेम विधेम हविषा हविषा विधेम देवेति विधेम उपजामगृहीत उपजामगृहीत प्रजापतये प्रजापतये उपजामगृहीत उपजामगृहीत प्रजापतये उपजामगृहीत इत्युपजामा गृहीतः प्रजापतये प्रजापतये त्वा प्रजापतये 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 त्वाजुष्टं जुष्टं त्वा प्रजापतये प्रजापतये त्वाजुष्टं प्रजापतये त्वाजुष्टं जुष्टं त्वाजुष्टं गृह्णामि गृह्णामि जुष्टं त्वाजुष्टं गृह्णामि गृह्णामि जुष्टं जुष्टं गृह्णामि तस्य तस्य गृह्णामि जुष्टं जुष्टं गृह्णामि तस्य गृह्णामि तस्य गृह्णामि गृह्णामि तस्य तस्मै तेजस्तेजस्तस्मै तस्मै तस्मै महिम्ने महिम्ने तस्मै तस्मै महिम्ने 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 प्रजापतये प्रजापतये महिम्ने महिम्ने प्रजापतये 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 महिम्ने महिम्ने प्रजापतये स्वाहा स्वाहा प्रजापतये महिम्ने महिम्ने प्रजापतये स्वाहा प्रजापतये स्वाहा स्वाहा प्रजापतये प्रजापतये स्वाहा प्रजापतये स्वाहेति स्वाहा ब्रह्मन् ब्रह्मन्ना ब्रह्मन् ब्राह्मणो ब्राह्मणो ब्रह्मन्ना ब्रह्मन् ब्राह्मणः ब्राह्मणो ब्राह्मणो ब्रह्मन् ब्रह्मन् ब्राह्मणो ब्रह्मवत्तसे ब्रह्मवत्तसे ब्राह्मणो ब्रह्मन् ब्रह्मन् ब्राह्मणो ब्रह्मवत्तसे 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 ब्राह्मणो ब्राह्मणो ब्रह्मवत्तसे जायतां ब्रह्मवत्तसे ब्राह्मणो ब्राह्मणो ब्रह्मवत्तसे जायतां ब्रह्मवत्तसे शूर इषव्यो राजन्यो राजन्य इषव्यः शूरः शूर इषव्य इषव्यः शूरो महारथो महारथः शूर इषव्य इषव्यः शूरो महारथः महारथः शूरो महारथो जायतां महारथः शूरो महारथो जायतां महारथो जायतां दोग्ध्री जायतां महारथो जायतां दोग्ध्री महारथ इति महारथः दोग्ध्री जायतां
सूर्यंयुजं सूर्यमक्रग्वस्ताक्रग्वस्तसूर्यंयुजम् सूर्यंयुजं सूर्यमकृताकृतयुजमकृताकृतयुजमकृताकृतयुजमकृतवाजी वाज्यकृतयुजमकृतवाजी वाज्यकृताकृतवाज्यर्वा वाज्यकृताकृतवाज्यर्वा वाज्यर्वार्वा वाजी वाज्यर्वाग्निरग्निरर्वा वाजी वाज्यर्वाग्निः वाग्निस्ते तेग्निरग्निस्ते अग्निस्ते तेग्निरग्निस्ते वाजिनुवाजिन्ते अग्निरग्निस्ते वाजिन्ते वाजिनुवाजिन्ते देवाजिनुयुमवाजिन्ते देवाजिनुयुं वाजिनुयुं युमवाजिनुवाजिनुयुं गन्मनुयुमवाजिनुवाजिनुयुं गन्मनुयुं युं मनुत्वात्वानुयुं युं मनुत्वात्वान्मनुत्वात्वान्मनुत्वा स्वस्ति स्वस्तिरभारभे स्वस्ति स्वस्ति स्वस्तिरभेरभे स्वस्ति मामा स्वस्तिरभेरभे स्वस्ति मामा स्वस्ति स्वस्ति मासगो सम्मा स्वस्ति स्वस्ति मासं मासगो सम्मा मासं पारय पारय सम्मा मासं पारय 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 तगो सम्पारय वायुर्वायुः पारय तगो सम्पारय वायुः वायुः पारय पारय वायुस्ते वायुः पारय पारय वायुस्ते वायुस्ते दे वायुर्वायुस्ते वाजिनुवाजिन्ते वायुर्वायुस्ते वाजिन्ते देवाजिनुयुं युमवाजिन्ते देवाजिनुयुं वाजिनुयुं युमवाजिनुवाजिनुयुं गन्मनुयुमवाजिनुवाजिनुयुं गन्मनुयुं युं मनुत्वात्वानुयुं युं मनुत्वात्वान्मनुत्वात्वान्मनुत्वा आरभे स्वस्ति स्वस्तिरभारभे स्वस्ति स्वस्ति स्वस्तिरभेरभे स्वस्ति मामा स्वस्तिरभेरभे स्वस्ति मामा स्वस्ति स्वस्ति मासगो सम्मा स्वस्ति स्वस्ति मासं मासगो सम्मा मासं पारय पारय सम्मा मासं पारय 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 सगो सम्पारयादित्य आदित्यः पारय सगो सम्पारयादित्यः आदित्यः पारय पारयादित्यस्ते आदित्यः पारय पारयादित्यस्ते आदित्यस्ते आदित्य आदित्यस्ते वाजिनुवाजिन्त आदित्य आदित्यस्ते वाजिन्ते देवाजिनुयुं युमवाजिन्ते देवाजिनुयुं वाजिनुयुं युमवाजिनुवाजिनुयुं गन्मनुयुमवाजिनुवाजिनुयुं गन्मनुयुं युं मनुत्वात्वानुयुं युं मनुत्वात्वान्मनुत्वात्वान्मनुत्वा आरभे स्वस्ति स्वस्तिरभारभे स्वस्ति स्वस्ति स्वस्तिरभेरभे स्वस्ति मामा स्वस्तिरभेरभे स्वस्ति मामा स्वस्ति स्वस्ति मासगो सम्मा स्वस्ति स्वस्ति मासं मासगो सम्मा मासं पारय पारय सम्मा मासं पारय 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 सगो सम्पारय प्राणधृक् प्राणधृक् पारय सगो सम्पारय प्राणधृक् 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 पारय पारय प्राणधृगस्य प्राणधृक् पारय पारय प्राणधृगसि प्राणधृगस्य प्राणधृक् प्राणधृगति प्राणं प्राणमधि प्राणधृक् प्राणधृगति प्राणं प्राणधृगति प्राणाधृग प्राणं प्राणमस्य प्राणं मे प्राणमस्य प्राणं मे प्राणं प्राणं मे त्रिमोह त्रिमोह मे प्राणं प्राणं मे त्रिमोह प्राणमिति प्राणं मे त्रिमोह त्रिमोह मे त्रिमोह व्यानधृक् व्यानधृक् त्रिमोह मे त्रिमोह व्यानधृक् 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 त्रिमोह त्रिमोह व्यानधृगस्य व्यानधृक् त्रिमोह त्रिमोह व्यानधृगसि व्यानधृगस्य व्यानधृक् व्यानधृगसि व्यानं व्यानमसि व्यानधृक् व्यानधृगसि व्यानं व्यानधृगसि व्यानाधृग ज्ञानमस्य ज्ञानं मे ज्ञानमस्य ज्ञानं मे ज्ञानं मे ज्ञानं मे ध्रुवः ध्रुवः मे ज्ञानं मे ध्रुवः ज्ञानमिति मे अहं मे ध्रुवः ध्रुवः मे ध्रुवः पानधृग पानधृग ध्रुवः मे ध्रुवः पानधृग पानधृग ध्रुवः ध्रुवः पानधृगस्य पानधृग ध्रुवः ध्रुवः पानधृगसि पानधृगस्य पानधृग पानधृगस्य पानमपानमस्य पानधृग पानधृगस्य पानं पानधृगस्य पानधृगस्य पानमपानमस्य पानं मे पानमस्य पानं मे
पानमपानं मे द्रुगुंह द्रुगुंह मे पानमपानं मे द्रुगुंह पानमित्यपानं मे द्रुगुंह द्रुगुंह मे द्रुगुंह चक्षुश्चक्षुर्द्रुगुंह मे द्रुगुंह चक्षुः चक्षुश्चक्षुर्द्रुगुंह द्रुगुंह चक्षुरस्य चक्षुर्द्रुगुंह द्रुगुंह चक्षुरसि चक्षुश्चक्षुरसि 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 चक्षुः चक्षुश्चक्षुरस्य चक्षुर्मयि मयि चक्षुरस्य चक्षुर्मयि मयि मयि चक्षुश्चक्षुर्मयि धेहि धेहि मयि चक्षुश्चक्षुर्मयि धेहि मयि धेहि धेहि मयि मयि धेहि श्रोत्रं धेहि मयि मयि धेहि श्रोत्रं श्रोत्रं धेहि धेहि श्रोत्रमस्य श्रोत्रं धेहि धेहि श्रोत्रमसि श्रोत्रमस्य श्रोत्रमसि श्रोत्रमसि श्रोत्रं श्रोत्रमसि श्रोत्रं श्रोत्रमस्य श्रोत्रं मयि मयि श्रोत्रमस्य श्रोत्रं मयि मयि श्रोत्रं मयि धेहि धेहि मयि श्रोत्रं मयि धेहि ्यायुरायुर्धेहि मयि मयि धेक्यायुः ैक्यायुरायुर्धेहि धेक्यायुरस्यस्यायुर्धेहि धेक्यायुरसि आयुरस्यायुरायुरस्यायुरायुरस्यायुरायुरस्यायुः अस्यायुरायुरस्यस्यायुर्मयि मय्यायुरस्यस्यायुर्मयि मयि मय्यायुरायुर्मयि धेहि धेहि मय्यायुरायुर्मयि धेहि मयि धेहि धेहि मयि मयि धेहि बीजं बीजं जग्नि जग्नि बीजं वष्टा वष्टा बीजं जग्नि जग्नि बीजं वष्टा बीजं वष्टा वष्टा बीजं बीजं वष्टा पर्जन्यः पर्जन्यो वष्टा बीजं बीजं वष्टा पर्जन्यः वष्टा पर्जन्यः पर्जन्यो वष्टा वष्टा पर्जन्यः पक्ता पक्ता पर्जन्यो वष्टा वष्टा पर्जन्यः पक्ता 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 पर्जन्यः पर्जन्यः पक्ता सस्यगो सस्यं पक्ता पर्जन्यः पर्जन्यः पक्ता सस्यं पक्ता सस्यगं सस्यं पक्ता पक्ता सस्यगं सुविफला सुविफला सस्यं पक्ता पक्ता सस्यगं सुविफला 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 सस्यगं सस्यगं सुविफला औषधय औषधय सुविफला सस्यगं सुविफला औषधयः फला औषधय औषधय सुविफला सुविफला औषधय स्वधिचरणा स्वधिचरण औषधय सुविफला सुविफला औषधय स्वधिचरणा औषधय स्वधिचरणा स्वधिचरण औषधय औषधय स्वधिचरणेयमियज्ञस्वधिचरण औषधय औषधय स्वधिचरणेयमियज्ञस्वधिचरणा स्वधिचरणेयकंसोपसदनः सोपसदन यज्ञस्वधिचरणा स्वधिचरणेयकंसोपसदनः अधिचरणेदिसो अधिचरणा सोपसदन इयमियकंसोपसदनोऽग्निरग्निः सोपसदन इयमियकंसोपसदनोऽग्निः सोपसदनोऽग्निरग्निः सोपसदनः सोपसदनोऽग्निः स्वध्यक्षग्निः स्वध्यक्षमग्निः सोपसदनः सोपसदनोऽग्निः स्वध्यक्षम् स्वध्यक्षग्निः स्वध्यक्षमग्निरग्निः स्वध्यक्षमन्तरिक्षमन्तरिक्षग्निः स्वध्यक्षमग्निरग्निः स्वध्यक्षमन्तरिक्षम् स्वध्यक्षमन्तरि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 क्ष
अन्तरिक्षमन्तरिक्षगुं सुपावः पवमानः पवमानः सुपावो अन्तरिक्षमन्तरिक्षगुं सुपावः पवमानः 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 सुपावः सुपावः पवमानः सुपस्थाना सुपस्थाना पवमानः सुपावः सुपावः पवमानः सुपस्थाना पवमानः सुपस्थाना सुपस्थाना पवमानः पवमानः सुपस्थाना द्यौ द्यौ सुपस्थाना पवमानः पवमानः सुपस्थाना द्यौ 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 सुपस्थाना सुपस्थाना द्यौ शिवगुं शिवं द्यौ सुपस्थाना सुपस्थाना द्यौ शिवं सुपस्थानेति सुपस्थाना शिवं द्यौ शिवमसावसौ शिवं द्यौ शिवमसौ शिवमसावसौ शिवगं शिवमसौ तपन्तपन्नसौ शिवगं शिवमसौ तपन्ने तपन्तपन्नसावसौ तपन यथा पूर्वं तपन्नसावसौ तपन यथा पूर्वं तपन यथा पूर्वं तपन्तपन यथा पूर्वमहोरात्रे अहोरात्रे यथा पूर्वं तपन्तपन यथा पूर्वमहोरात्रे पूर्वमहोरात्रे अहोरात्रे यथा पूर्वमहोरात्रे
पञ्चदशनः पञ्चदशनोहोरात्रे यथा पूर्वमहोरात्रे पञ्चदशिनः पूर्वमिति यथा पूर्वम् होरात्रे पञ्चदशनः पञ्चदशनोहोरात्रे अहोरात्रे पञ्चदशनोऽर्धमासाः पञ्चदशनोहोरात्रे अहोरात्रे पञ्चदशनोऽर्धमासाः अहोरात्रे रात्रे अर्धमासाः पञ्चदशनः पञ्चदशनोऽर्धमासाः त्रिपुंशनः पञ्चदशनः पञ्चदशनोऽर्धमासाः त्रिपुंशनः दशिन इति पञ्चदशिनः त्रिपुंशनोऽर्धमासाः त्रिपुंशनो मासाः त्रिपुंशनोऽर्धमासाः मासा इत्यर्था त्रिपुंशनो मासाः क्लुप्ता मासाः त्रिपुंशनो मासाः क्लुप्ता मासा क्लुप्ता ऋतवः क्लुप्ता मासा क्लुप्ता ऋतवः क्लुप्ता ऋतवः शान्त ऋतवः क्लुप्ता ऋतवः शान्तः शान्त ऋतवः शान्तः संवत्सरः शान्त ऋतवः शान्तः संवत्सरः शान्तः संवत्सरः संवत्सर इति संवत्सरः अष्टाकपाल आग्नेयोऽष्टाकपालः सौम्योऽष्टाकपाल आग्नेयोऽष्टाकपालः सौम्यः सौम्योऽष्टाकपालोष्टाकपालः सौम्यश्चरुश्चरुः सौम्योऽष्टाकपालोष्टाकपालः सौम्यश्चरुः विकृष्टाकपालः सौम्यश्चरुश्चरुः सौम्यश्चरुः सावित्रश्चरुः सौम्यश्चरुः सावित्रश्चरुश्चरुः सावित्रोऽष्टाकपालोष्टाकपालः सावित्रश्चरुश्चरुः सावित्रोऽष्टाकपालः सावित्रोऽष्टाकपालोष्टाकपालः सावित्रोऽष्टाकपालः पौष्णोऽष्टाकपालः सावित्रोऽष्टाकपालः पौष्णः पौष्णोऽष्टाकपालोष्टाकपालः पौष्णश्चरुश्चरुः पौष्णोऽष्टाकपालोष्टाकपालः पौष्णश्चरुः अष्टाकपाल इत्यष्टाकपालः पौष्णश्चरु रौद्रश्चरुः पौष्णश्चरु रौद्रः रौद्रश्चरु रग्नये चरु रौद्रश्चरु रग्नये जलश्चररग्नये वैश्वानरायाग्नये जलश्चररग्नये वैश्वानरायाग्नये वैश्वानराय द्वादशकपालो वैश्वानरायाग्नये वैश्वानराय द्वादशकपालः वैश्वानराय द्वादशकपालो वैश्वानराय द्वादशकपालो मृगाधरे द्वादशकपालो वैश्वानराय द्वादशकपालो मृगाधरे द्वादशकपालो मृगाधरे यदि मृगाधरे द्वादशकपालो मृगाधरे यदि द्वादशकपाल इति द्वादशकपालः यदि मृगाधरे यदि मृगाधरे यदि आखर इति मृग आखरे यदि नागच्छेन्न यदि नागच्छेदग्नयेग्नय आगच्छेदग्नये गुंहोमुचेग्नय आगच्छेदग्नये गुंहोमुचे आगच्छेदित्यागच्छेत् गुंहोमुचेग्नये गुंहोमुचेष्टाकपालो गुंहोमुचेग्नये गुंहोमुचेष्टाकपालः गुंहोमुचेष्टाकपालोष्टाकपालो गुंहोमुचेष्टाकपालः सौर्यमष्टाकपालो गुंहोमुचेष्टाकपालः सौर्यम् मुचे अष्टाकपालः सौर्यमष्टाकपालोष्टाकपालः
वयः पयः सौर्यमष्टाकपालोऽष्टाकपालः सौर्यं वयः सौर्यं वयः पयः सौर्यगं सौर्यं वयो वायव्यो वायव्यः पयः सौर्यगं सौर्यं वयो वायव्यः वायव्यः पयः पयो वायव्य आच्यभाग आच्यभागो वायव्यः पयः पयो वायव्य आच्यभागः वायव्य आच्यभाग आच्यभागो वायव्यो वायव्य आच्यभागः आच्यभाग इत्याच्यभागः एकं होमचेकं होमचेष्टयेष्टयेकं होमचेष्टाकपालोष्टाकपालोकं होमचेष्टयेष्टयेकं होमचेष्टाकपालः होमचेष्टाकपालोष्टाकपालोकं होमचेकं होमचेष्टाकपाल इन्द्रायेन्द्रायाष्टाकपालोकं होमचेकं होमचेष्टाकपाल इन्द्राय होमुच इत्यकं मुचे इन्द्रायेन्द्रायाष्टाकपालोष्टाकपाल इन्द्रायागुं होमुचेगुं होमुच इन्द्रायाष्टाकपालोष्टाकपाल इन्द्रायागुं होमुचे अष्टाकपाल इत्यष्टाकपालः इन्द्रायागुं होमुचेगुं होमुच इन्द्रायेन्द्रायागुं होमुच एकादशकपाल एकादशकपालोगुं होमुच इन्द्रायेन्द्रायागुं होमुच एकादशकपालः होमुच एकादशकपाल एकादशकपालोगुं होमुचेगुं होमुच एकादशकपालो मित्रावरुणाभ्याम् एकादशकपालोगुं होमुचेगुं होमुच एकादशकपालो मित्रावरुणाभ्याम् एकादशकपालो मित्रावरुणाभ्याम् एकादशकपाल एकादशकपालो मित्रावरुणाभ्यामागोमुभ्यामागोमुभ्याम् मित्रावरुणाभ्याम् एकादशकपाल एकादशकपालो मित्रावरुणाभ्यामागोमुभ्याम् एकादशकपाल इत्येकादशकपालः मित्रावरुणाभ्यामागोमुभ्यामागोमुभ्याम् मित्रावरुणाभ्यामागोमुभ्याम् पयस्या गोमुभ्याम् मित्रावरुणाभ्यामागोमुभ्याम् पयस्या मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् पयस्या गोमुभ्यामागोमुभ्याम् पयस्या वायो सावित्रो वायो सावित्रः पयस्या गोमुभ्यामागोमुभ्याम् पयस्या वायो सावित्रः गोमुभ्यामित्या गोमुगोभ्याम् पयस्या वायो सावित्रो वायो सावित्रः पयस्या वायो सावित्र आगोमुभ्यामागोमुभ्याम् वायो सावित्रः पयस्या वायो सावित्र आगोमुभ्याम् सावित्र गोमुभ्यामागोमुभ्याम् वायो सावित्रो वायो सावित्र गोमुभ्याम् चरुश्चरुरा गोमुभ्याम् वायो सावित्रो वायो सावित्र गोमुभ्याम् चरुः वायो सावित्र इति वायो सावित्रः गोमुभ्याम् चरुश्चरुरा गोमुभ्यामागोमुभ्याम् चरुरश्रुभ्याम् चरुरा गोमुभ्यामागोमुभ्याम् चरुरश्रुभ्याम् आगोमुभ्यामित्यागोमुगभ्याम् चरुश्चरुरश्रुभ्यामागोमुभ्यामश्रुभ्याम् अश्वभ्यामागोमुभ्यामागोमुभ्यामश्वभ्यामश्वभ्यामागोमुभ्याम् धाना आगोमुभ्यामश्वभ्यामश्वभ्यामागोमुभ्याम् धाना आगोमुभ्याम् धाना आगोमुभ्यामागोमुभ्याम् धाना मरुद्भ्यो धाना आगोमुभ्यामागोमुभ्याम् धाना मरुद्भ्यः धाना मरुद्भ्यो धाना मरुद्भ्य एनोमुभ्यो मरुद्भ्यो धाना मरुद्भ्य एनोमुभ्यः सप्तकपाल एनोमुभ्यो मरुद्भ्य एनोमुभ्यः सप्तकपालः इति मरुद्भ्यः सप्तकपाल एनोमुभ्यः सप्तकपालो विश्वेभ्यः सप्तकपाल एनोमुभ्यः सप्तकपालो विश्वेभ्यः एनोमुभ्य इत्येनोमुभ्यः विश्वेभ्यः सप्तकपालो विश्वेभ्यो देवेभ्यो विश्वेभ्यः सप्तकपालो विश्वेभ्यो देवेभ्यः
विश्वेभ्यो विश्वेभ्यो देवेभ्य एनोमुभ्यो एनोमुभ्यो देवेभ्यो विश्वेभ्यो विश्वेभ्यो देवेभ्य एनोमुभ्यः देवेभ्य एनोमुभ्य एनोमुभ्यो देवेभ्यो देवेभ्य एनोमुभ्यो द्वादशकपालो द्वादशकपाल एनोमुभ्यो देवेभ्यो देवेभ्य एनोमुभ्यो द्वादशकपाल एनोमुभ्य एनोमुभ्यो द्वादशकपालो नमस्यानुमत्यै द्वादशकपाले नोमुभ्य एनोमुभ्यो द्वादशकपालो नमत्यै एनोमुभ्य इत्येनोमुभ्यः द्वादशकपालो नमत्या अनुमत्यै द्वादशकपालो द्वादशकपालो नमत्यै जलश्चलो नमत्यै द्वादशकपालो द्वादशकपालो नमत्यै जलो द्वादशकपाल इति द्वादशकपालः अनुमत्यै जलश्चलो नमत्या अनुमत्यै जलरग्नये अग्नये जलो नमत्या अनुमत्यै जलरग्नये अग्नये जलश्चलरग्नये वैश्वानराय वैश्वानरायाग्नये जलश्चलरग्नये वैश्वानराय वैश्वानराय वैश्वानरायाग्नये अग्नये वैश्वानराय द्वादशकपालो द्वादशकपालो वैश्वानरायाग्नये अग्नये वैश्वानराय द्वादशकपालः वैश्वानराय द्वादशकपालो द्वादशकपालो वैश्वानराय वैश्वानराय द्वादशकपालो द्यावा पृथिवीभ्यां द्वादशकपालो वैश्वानराय वैश्वानराय द्वादशकपालो द्यावा पृथिवीभ्यां द्वादशकपालो द्यावा पृथिवीभ्यां द्वादशकपालो द्वादशकपालो द्यावा पृथिवीभ्यामगो होमभ्यां द्यावा पृथिवीभ्यां भाजवे भाजवे नमन्तु सकुशं नमन्तु भाजवे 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 नमन्तु नमन्तु भाजवे सकुशं भाजवे नमन्तु नमन्तु भाजवे भाजवे सकुशं भाजवे भाजवे समनमदनमत्तं भाजवे भाजवे समनमदनमत्सकं समनमदन्तरिक्षायान्तरिक्षाया नमत्सकं समनमदन्तरिक्षाय अन्तरिक्षायान्तरिक्षाया नमदनमदन्तरिक्षाय सकुशमन्तरिक्षाय नमदनमदन्तरिक्षाय अन्तरिक्षाय सकमुदमन्तरिक्षायान्तरिक्षाय समनमदनमत्समन्तरिक्षायान्तरिक्षाय
सूर्यो यथा नमदनमद्यथा सूर्यः सूर्यो यथा यथा सूर्यो दिवा दिवा सूर्यो यथा यथा सूर्यो दिवा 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 सूर्यः सूर्यो दिवा चन्द्रमसे चन्द्रमसे दिवा सूर्यः सूर्यो दिवा चन्द्रमसे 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 दिवा दिवा चन्द्रमसे सकुंसं चन्द्रमसे दिवा दिवा चन्द्रमसे चन्द्रमसे सकुंसं चन्द्रमसे चन्द्रमसे समनमदनमत्सं चन्द्रमसे चन्द्रमसे नक्षत्रेभ्यो नक्षत्रेभ्यो नमस्तकं समनमन्नक्षत्रेभ्यः नक्षत्रेभ्यो नक्षत्रेभ्यो नमदनमन्नक्षत्रेभ्यः सकुंसं नक्षत्रेभ्यो नमदनमन्नक्षत्रेभ्यः नक्षत्रेभ्यः सकुंसं नक्षत्रेभ्यो नक्षत्रेभ्यः समनमदनमत्सं नक्षत्रेभ्यो नक्षत्रेभ्यः समनमदनमत्सकं समनमद्यथा यथा नमत्सकं समनमद्यथा यथा वरुणो वरुणो यथा नमदनमद्यथा वरुणः वरुणो वरुणो यथा यथा वरुणोद्भिरद्भिर्वरुणो यथा यथा वरुणोद्भिः वरुणोद्भिरद्भिर्वरुणो वरुणोद्भिः साम्ने साम्नेद्भिर्वरुणो वरुणोद्भिः साम्ने साम्ने साम्नेद्भिरद्भिः साम्ने सकुं सकुं साम्नेद्भिरद्भिः साम्ने यथा यथा नमदनमद्यथा साम साम यथा नमदनमद्यथा साम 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 यथा यथा सामच्चा साम यथा यथा सामच्चा साम सामच्चा ब्रह्मणे ब्रह्मण ऋचा साम सामच्चा ब्रह्मणे ब्रह्मणे ब्रह्मण ऋचा ब्रह्मणे सकुंसं ब्रह्मण ऋचा ब्रह्मणे सं ब्रह्मणे सकुंसं ब्रह्मणे ब्रह्मणे समनमदनमत्सं ब्रह्मणे ब्रह्मणे समनमदनमत्सकुं समनमच्छत्राय क्षत्राय नमत्सकुं समनमच्छत्राय क्षत्राय क्षत्राय नमदनमच्छत्राय सकुंसं क्षत्राय नमदनमच्छत्राय क्षत्राय सकुंसं क्षत्राय क्षत्राय समनमदनमत्सं क्षत्राय क्षत्राय समनमदनमत्सकुं समनमद्यथा यथा नमत्सकुं समनमद्यथा यथा यथा
शत्रेण राज्ञे राज्ञे समो राज्ञे राज्ञे समनमदन मत्समो राज्ञे राज्ञे समनमद समनमदन मत्समो समनमद्विषे विषेण मत्समो समनमद्विषे विषे विषेण मदनमद्विषे समो संविषेण मदनमद्विषे संविषे समो संविषे विषे समनमदन मत्सं विषे विषे समनमद समनमदन मत्समो समनमद्यथा यथा मत्समो समनमद्यथा मद्यथा यथा नमदन मद्यथा राजा राजा यथा नमदन मद्यथा राजा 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 यथा यथा राजा विषा विषा राजा यथा यथा राजा विषा राजा विषा विषा राजा राजा विशारथाय रथाय विषा राजा राजा विशारथाय विशारथाय रथाय विषा विशारथाय सगो सगो रथाय विषा विशारथाय संरथाय सगो सगो रथाय रथाय समनमदन मत्सगो रथाय रथाय समनमद समनमदन मत्सगो समनमदश्वेभ्यो श्वेभ्यो नमत्सगो समनमदश्वेभ्यः मदश्वेभ्यो श्वेभ्यो नमदन मदश्वेभ्यः सगो समश्वेभ्यो नमदन मदश्वेभ्यः समश्वेभ्यः सगो समश्वेभ्यो श्वेभ्यः समनमदन मत्समश्वेभ्यो श्वेभ्यः समनमद समनमदन मत्सगो समनमद्यथा यथा नमत्सगो समनमद्यथा यथा यथा नमदन मद्यथा रथो रथो यथा नमदन मद्यथा रथः रथो रथो यथा यथा रथो स्वैरस्वैरथो यथा यथा रथो स्वैरस्वैरथो रथो स्वै प्रजापतये प्रजापतये स्वैरथो रथो स्वै प्रजापतये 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 स्वैरस्वै प्रजापतये सगोसं प्रजापतये स्वैरस्वै प्रजापतये सं प्रजापतये सगोसं प्रजापतये प्रजापतये समनमदन मत्सं प्रजापतये प्रजापतये समनमतु प्रजापतये प्रजापतये समनमदन मत्सगो समनमद्भूतेभ्यो भूतेभ्यो नमत्सगो समनमद्भूतेभ्यः भूतेभ्यो भूतेभ्यो नमदनमद्भूतेभ्यः सगो सम्भूतेभ्यो नमदनमद्भूतेभ्यः सम्भूतेभ्यः सगो सम्भूतेभ्यो भूतेभ्यः समनमदनमत्सम्भूतेभ्यो भूतेभ्यः समनमद समनमदनमत्सगो समनमद्यथा यथा नमत्सगो समनमद्यथा नमद्यथा यथा नमदनमद्यथा प्रजापतिः प्रजापतिर्यथा नमदनमद्यथा प्रजापतिः प्रजापतिः प्रजापतिर्यथा यथा प्रजापतिर्भूतैर्भूतैः प्रजापतिर्यथा यथा प्रजापतिर्भूतैः प्रजापतिः प्रजापतिर्भूतैः समनमद्भूतैः प्रजापतिः प्रजापतिर्भूतैः समनमद सन्नतयः सन्नतयो भद्रा भद्रा सन्नतयः सगो सगो सन्नतयो भद्रा भद्रा सन्नतयः सन्नतयः सगो विदधा
तेभिर्नो अद्याद्यभिर्नो अद्याद्यनो नो अद्य पथिभिर्पथिभिरद्यनो नो अद्य पथिभिः अद्य पथिभिरद्याद्य पथिभिः सुगेभिः पथिभिरद्याद्य पथिभिः सुगेभिः पथिभिः सुगेभिः रक्ष सुगेभिः पथिभिः सुगेभिः रक्ष रक्ष सुगेभिः रक्षा च रक्ष सुगेभिः रक्षा च रक्षा जनो रक्ष जनः जनो अध्यधिनश्च जनो अध्यधिनो नो अधिचाधिनो नो अधिचाधिरजाध्यधिदेव देवजाध्यधिदेव देव ब्रूहि देव देव ब्रूहि ब्रूहि देव ब्रूहि ब्रूहि नमोर्दये नमो नमोर्दये पृथिवीक्षिते पृथिवीक्षिते नमो नमोर्दये पृथिवीक्षिते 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 लोकस्पृते पृथिवीक्षिते पृथिवीक्षिते लोकस्पृते पृथिवीक्षिते लोकस्पृते पृथिवीक्षिते लोकस्पृते लोकं लोकस्पृते पृथिवीक्षिते लोकस्पृते लोकं पृथिवीक्षिते लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृते लोकमस्मै लोकमस्मै यजमानाय यजमानायास्मै लोकमस्मै यजमानाय यजमानायास्मै यजमानाय देहि यजमानायास्मै यजमानाय देहि यजमानाय देहि नमो नमो देहि यजमानाय देहि नमः नमो देहि नमो भाजवे नमो देहि नमो भाजवे नमो भाजवे अंतरिक्षक्षिते भाजवे नमो भाजवे अंतरिक्षक्षिते भाजवे अंतरिक्षक्षिते लोकस्पृते अंतरिक्षक्षिते भाजवे अंतरिक्षक्षिते लोकस्पृते अंतरिक्षक्षिते लोकस्पृते अंतरिक्षक्षिते लोकस्पृते लोकस्पृते अंतरिक्षक्षिते लोकस्पृते लोकं अंतरिक्षक्षिते लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृते लोकमस्मै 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 यजमानायास्मै लोकमस्मै यजमानाय देहि यजमानायास्मै यजमानाय देहि यजमानाय देहि नमो नमो देहि यजमानाय देहि नमः
अश्वस्य वा उषा उषा वा अश्वस्य वै वा अश्वस्य मेध्यस्य मेध्यस्याश्वस्य वै वा अश्वस्य मेध्यस्य मेध्यस्याश्वस्य मेध्यस्य शिरशिरो मेध्यस्याश्वस्य मेध्यस्य शिरः मेध्यस्य शिरशिरो मेध्यस्य मेध्यस्य शिरः सूर्यः सूर्यशिरो मेध्यस्य मेध्यस्य शिरः सूर्यः श्रोत्रं चन्द्रमा प्राणः प्राणश्चन्द्रमा श्रोत्रम् श्रोत्रं चन्द्रमा श्रोत्रं दिशो दिश श्रोत्रं चन्द्रमा श्रोत्रं दिशः श्रोत्रं दिशः पादाः पादादिशः श्रोत्रं दिशः संवत्सराङ्गान्यङ्गानि संवत्सर आत्मात्मा संवत्सराङ्गान्यङ्गानि संवत्सर आत्मा संवत्सर संवत्सर आत्मा रश्मयो रश्मय आत्मा संवत्सर संवत्सर आत्मा रश्मयः संवत्सर इति संवत्सरः रश्मयो रश्मय आत्मात्मा रश्मयः केशः केशा रश्मय आत्मात्मा रश्मयः केशाः रश्मयो रश्मयः केशा नक्षत्राणि नक्षत्राणि केशा रश्मयो रश्मयः केशा नक्षत्राणि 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 केशाः केशा नक्षत्राणि रूपगो रूपं नक्षत्राणि केशाः केशा नक्षत्राणि
नक्षत्राणि रूपम् नक्षत्राणि रोमनो रोमन् नक्षत्राणि नक्षत्राणि रोमन् तारकास्तारका रोमन् नक्षत्राणि नक्षत्राणि रोमन् तारकास्तारका रूपको रूपम् तारका अस्थान्यस्थानि तारका रूपको रूपम् तारका अस्थानि अस्थान्यस्थानि तारका अस्थानि नभो नभोस्थानि तारकास्तारका अस्थानि नभः मुखं वैश्वानरः वैश्वानरो वैश्वानरो मुखं मुखं वैश्वानरो व्याप्तं व्याप्तं वैश्वानरो मुखं मुखं वैश्वानरो व्याप्तं वैश्वानरो व्याप्तं व्याप्तं वैश्वानरो वैश्वानरो व्याप्तमो समुद्रः समुद्रो व्याप्तं वैश्वानरो वैश्वानरो व्याप्तमो समुद्रः समुद्रो व्याप्तं व्याप्तको समुद्र उदरको समुद्र व्याप्तं व्याप्तको समुद्र उदरं व्याप्तमिति आत्तं समुद्र उदरको समुद्र उदरमन्तरिक्षमुदरको समुद्र उदरमन्तरिक्षं वायुः वायुरन्तरिक्षमुदरमन्तरिक्षं वायुः अन्तरिक्षं वायुरन्तरिक्षमन्तरिक्षं वायुर्या वा पृथिवी वायुरन्तरिक्षमन्तरिक्षं वायुर्या वा पृथिवी वायुर्या वा पृथिवी वायुः वायुर्या वा पृथिवी आण्डभाण्डोद्या वा पृथिवी वायुः वायुर्या वा पृथिवी आण्डो पृथिवी आण्डभाण्डोद्या वा पृथिवीद्या वा पृथिवी आण्डौ ग्राभाण्डोद्या वा पृथिवीद्या वा पृथिवी आण्डौ ग्रावा पृथिवी द्विजा वा पृथिवी आण्डौ ग्राभाण्डभाण्डौ ग्राभाषे पश्ये भो ग्राभाण्डभाण्डौ ग्राभाषे ग्राभाषे पश्ये भो ग्राभाषे भस्सो पश्ये भो ग्राभाषे भस्सो पश्ये भस्सो मोरे दोरे तस्सो पश्ये भस्सो मोरे दः मोरे दोरे भस्सो मोरे दो यद्यद्रे भस्सो मोरे दो यद्यद्रे गोरे दो यद्यञ्जभ्यते जञ्जभ्यते यद्रे दोरे दो यद्यञ्जभ्यते जञ्जभ्यते यद्यज्जञ्जभ्यते तत्तज्जञ्जभ्यते यद्यज्जञ्जभ्यते तत्तज्जञ्जभ्यते जञ्जभ्यते तद्विविधज्जञ्जभ्यते जञ्जभ्यते तद्विद्योतते वितत्तद्विद्योतते विविद्योतते यद्यद्योतते विविद्योतते यद्योतते यद्विधोनुते विधोनुते यद्योतते यद्विधोनुते विधोनुते यद्यद्विधोनुते तत्तद्विधोनुते यद्यद्विधोनुते विधोनुते तत्स्तनयति स्तनयति तद्विधोनुते तत्स्तनयति स्तनयति तत्तत्स्तनयति यद्यत्स्तनयति तत्तत्स्तनयति यद्यत्स्तनयति स्तनयति यन्मेहति नेहति यत्स्तनयति
जायति यन्मे हति मे हति यज्जन्मे हति तत्तन्मे हति यज्जन्मे हति तत् मे हति तत्तन्मे हति मे हति तत्वर्षति वर्षति तन्मे हति मे हति तत्वर्षति वर्षति तत्तत्वर्षति वाक् वाक् वर्षति तत्तत्वर्षति वाक् वर्षति वर्षति वागेवैव वाक् वर्षति वर्षति वागेव देवैव वाक् वागेवास्यास्यैव वाक् वागेवास्य देवास्यास्यैवैवास्य वाक् वागस्यैवैवास्य वाक् वागस्यास्य वागहरहर्वागस्यास्य वागः जायमानस्य जायमानस्याश्वस्य वैवाश्वस्य जायमानस्य जायमानस्याश्वस्याश्वस्य जायमानस्य महिमा महिमा जायमानस्याश्वस्याश्वस्य जायमानस्य महिमा जायमानस्य महिमा महिमा जायमानस्य महिमा पुरस्तात् पुरस्तान् महिमा जायमानस्य महिमा पुरस्तात् पुरस्तात् महिमा महिमा पुरस्तात् जायते जायते पुरस्तात् महिमा महिमा पुरस्तात् जायते पुरस्तात् जायते जायते पुरस्तात् पुरस्तात् जायते रात्रि रात्रिर्जायते पुरस्तात् पुरस्तात् जायते रात्रिः रात्रिर्जायते जायते रात्रिरेण मेन को रात्रिर्जायते जायते रात्रिरेण मेन को रात्रि रात्रिरेणं महिमा महिमैन को रात्रिरेणं महिमा महिमा महिमैन मेनं महिमा पश्चात् पश्चात् महिमैन मेनं महिमा पश्चात् पश्चात् महिमा महिमा पश्चादन्वनु पश्चात् महिमा महिमा पश्चादनु पश्चादन्वनु पश्चात् पश्चादनु जायते जायतेनु पश्चात् पश्चादनु जायते जायते जायतेन्वनु जायत एतावेतौ जायतेन्वनु जायत एतौ जायत एतावेतौ जायते जायत एतौ वै वा एतौ जायते जायत एतौ वै वा एतावेतौ वै महिमानौ महिमानौ वा एतावेतौ वै महिमानौ महिमानौ वै वै महिमानावश्वमश्वं महिमानौ वै वै महिमानावश्वम् महिमानावश्वमश्वं महिमानौ महिमानावश्वमभितोऽभितोऽश्वं महिमानौ महिमानावश्वमभितः अभितोऽभितोऽश्वमश्वमभितः